ओम श्री परमात्मने नमः। विश्वं विष्णु वषट्कारः भूतभव्य भवत प्रभु भूतकृत भूतभृत भावः भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागति। अव्यय पुरुष साक्षी क्षेत्रज्ञ अक्षर एव च योग योगविदां नेता प्रधान पुरुषेश्वरः नारसिंहवपु श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः स्थाणु भूतादिनिधिर्व्ययो संभवः भावनः भर्ता प्रभवः प्रभु ईश्वरः स्वयंभू शंभु आदित्य पुष्कराक्ष महास्वनः अनादिनिधनः धाता विधाता धातुरुत्तमः अप्रमेय ऋषिकेशः पद्मनाभः अमरप्रभु विश्वकर्मा मनुत्वष्टा स्थविष्ट स्थविरो ध्रुवः अग्रह्य शाश्वतः कृष्णः लोहिताक्ष प्रतर्दनः प्रभूत त्रिककुब्धाम पवित्रं मंगलम परम ईशानः प्राणदः प्राणः ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भः भूगर्भः माधव मधुसूदनः ईश्वरः विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमः दुराधर्षः कृतज्ञ कृत्यात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरः व्यालः प्रत्यय सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादि अच्युतः वृषाकपि अमेयात्मा सर्वयोग विनिश्रितः वसु वसुमना सत्यः समात्मा सम्मितः समः अमोघः पुंडरीकाक्ष वृषकर्मा वृषाकृति रुद्रः बहुशिरा बभ्रु विश्वयोनि शुचिश्रवा अमृतः शाश्वती स्थाणु बरारोह महातपा सर्वगः सर्वविद्भानु विश्वक्सेन जनार्दनः वेदः वेदवित् अव्यंगः वेदांग वेदवित् कवि लोकाध्यक्ष सुराध्यक्षः धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट चतुर्भुजः व्राजिष्णुं भोजनं भोक्ता सहिष्णुं जगदादिजः अनघः विजयः जेता विश्वयोनि पुनर्वसु उपेन्द्रः वामनः प्रांशु अमोघ शुचिऊर्जितः अतीन्द्र संग्रह सर्गः धृतात्मा नियमा यमः वेद्य वैद्य सदा योगी वीरः माधवः मधु अतीन्द्रिय महामाय महोत्साह महाबलः महाबुद्धि महावीर्य महाशक्ति महाद्युति अनिर्देश्य वपु श्रीमान अमेयात्मा महाद्रिधृक् महेश्वास महीभर्ता श्रीनिवास सतां गति अनिरुद्ध सुरानंदः गोविंद गोविदांपति मरीचि दमनः हंसः सुपर्ण भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापति अमृत्यु सर्वद्रकसिंहः संधाता संधिमान् स्थिरः अजः दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा गुरु गुरुतमः धाम सत्य सत्यपराक्रमः निमिषः अनिमिषः सृग्वी वाचस्पतिरुदारधि अग्रणी ग्रामणी श्रीमान न्याय नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात आवर्तन निवृतात्मा संवृत संप्रमर्दनः अह संवर्तकः बहिन अनिलः धरणीधरः
सुप्रसादः प्रसन्नात्मा विश्वभुक् विभु सत्कर्ता सत्कृता साधु जनुः नारायण नरः असंख्येय अप्रमेय आत्मा विशिष्ट शिष्टकृत शुचि सिद्धार्थ सिद्ध संकल्पः सिद्धिद सिद्धि साधनः वृषाही वृषभः विष्णु वृषपर्वा वृषोदरः वर्धनः वर्धमानः विविक्त श्रुतिसागरः सुभुजः दुर्धरः वाग्मी महेन्द्र वसुदः वसु नैकरूपः बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरः मंत्रः चंद्रांशु भास्कर द्युति अमृतांशुद्भव भानु शशबिंदु सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाथः पवनः पावनः अनलः कामः कामकृत कान्तः कामः कामप्रदः प्रभु युगाधिकृत युगावर्तः नैकमाय महासनः अदृश्य व्यक्तरूपः सहस्रजित अनंतजित इष्ट अविशिष्ट शिष्टेष्टः शिखंडी नहुषः वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहु महीधरः अच्युतः प्रथितः प्राणः प्राणदः वासवानुजः अपां निधि अधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कंदः स्कंदधुरः धुर्य वायुवाहनः वासुदेवः बृहदभानु आदिदेवः पुरंदरः अशोकः तारणः तारः सूरः शौर्यजनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभः अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्षिः रुद्धः वृद्धात्मा महाक्षः गरुणध्वजः अतुलः सर्वः भीमः समयज्ञः हविर्हरि सर्वलक्षणलक्षिण्यः लक्ष्मीवान् समितिञ्जय विक्षरः रोहितः मार्गः हेतु दामोदरः सः महीधर महाभागः वेगवान् अमितासनः वैना क्षोभणा देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहना गुह व्यवसाय व्यवस्थानः संस्थानः स्थानदः ध्रुवः परर्धि परमस्पष्ट तुष्ट पुष्ट सुवेक्षणः रामः विरामः विरजः मार्गः नेय नय नय अनय वीर शक्तिमतां श्रेष्ठः धर्म धर्मविदुत्तमः वैकुंठ पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्न व्याप्त वायु अधोक्षजः ऋतु सुदर्शनः कालः परमेष्ठी परिग्रह उग्र संवत्सरः दक्षः विश्रामः विश्वदक्षिणः विस्तारः स्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थ अनर्थ महाकोशः महाभोगः महाधनः अनिर्विण्ड स्तविष्ठ अभूधर्मयूपः महामखः नक्षत्रनेमी नक्षत्री क्षमः क्षामः समीहनः यज्ञ यज्ञ महेज्यः क्रतु सत्रं शतां गतिम् सर्वदर्शी विमुक्तात्मा सर्वज्ञ ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहर जितक्रोधः वीरबाहु विदारणः स्वापनः स्ववशः व्यापी नैकात्मा नैककर्मकृत वत्सरः वत्सलः वत्सी रत्नगर्भः धनेश्वरः धर्मगुप धर्मकृत धर्मी सत असत क्षरम अक्षरम अभिज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तनेमी सत्वस्थः सिंह भूतमहेश्वरः आदिदेवः
महादेव देवेश देवभृद्गुरु उत्तरः गोपति गोप्ता ज्ञानगम्य पुरातनः विनय जय सत्यसंधः दशार्ह सात्वतांपति जीवः विनयता साक्षी मुकुंदो अमित विक्रमः अम्भोनिधि अनंतात्मा महोदधिशय अंतकः अजः महारः स्वाभाव्य जितामित्र प्रमोदनः आनंद नंदनः नंदः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञ मेदिनीपति त्रिपद दशादक्ष महाशृंगः कृतांतकृत महावराह गोविंद सुषेण कनकांगदी गुह्य गंभीरः गहनः गुप्त चक्रगदाधरः वेधा स्वांगः अजितः कृष्णः दृढ़ः संकर्षणो अच्युतः वरुणः वारुणः वृक्षः पुष्कराक्षः महामना भगवान् भगः आनंदी वनमाली हलायुधः आदित्य ज्योतिरादित्य सहिष्णु गतिसत्तमः सुधन्वा खंडपरशु दारुणः द्रविणप्रदः दिवस्पृक् सर्वदृक् व्यासः वाचस्पतिर्योनिजः त्रिसामा सामगः सामः निर्वाणं भेषजं भिषक् संन्यासकृत समः शान्तः निष्ठा शान्तिपरायणं शुभांगः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितः गोपतिं गोप्ता वृषभाक्ष वृषप्रिय अनिर्वर्ती निवृतात्मा संक्षेप्ता क्षेमकृत शिवः श्रीवत्सवक्षा श्रीवासः श्रीपति श्रीभतांबरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधर श्रीकरः श्रेयः श्रीमान लोकत्रयाश्रय स्वच्छ स्वंग सतानंद नंदी ज्योतिर्गणेश्वरः विजितात्मा अविधेयात्मा सत्कीर्ति छिन्न संशय उदीर्णः सर्वतश्चक्षु अनीशा शाश्वती स्थिरः भूषय भूषणः भूति विशोकः शोकनाशनः अर्चिष्मान् अर्चितः कुंभः विशुद्धात्मा विशोधनः अनिरुद्ध अप्रतिरथः प्रद्युम्न अमित विक्रमः कालनेमिनिः वीरः शौरी सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपु विष्णु वीर अनंत धनंजय ब्रह्मण्य ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मवित् ब्राह्मणः ब्राह्मी ब्रह्मज्ञ ब्राह्मण प्रिय महाक्रमः महाकर्मा महातेजा महोरगः महाक्रतु महायज्वा महायज्ञ महाहवि स्तव्य स्तप्रिय स्तोत्रम स्तुति स्तोतारण प्रिय पूर्णः पूरयिता पुण्यः पुण्यकीर्ति अनामय मनोजवः तीर्थकरः वसुरेता वसुप्रदः वासुदेवः वसुः वसुमना हवि सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनः यदुश्रेष्ठः सन्निवासः स्वयामुनः भूतावासः वासुदेवः सर्वासुनिलयः अनलः दर्पः दर्पदः द्रप्तः दुर्धरः अपराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्ति अमूर्तिमान अनेक मूर्ति अव्यक्त सतमूर्ति सताननः एकः नैकः सौः कः किं यत् तत् पदमनुत्तमं लोकबन्धु लोकनाथ माधवः भक्तवत्सलः सुवर्णवर्णः हेमांगः
वरांग चंदनांगदी वीरः विषमः शून्यः घृतासी अचलः चलः अमानी मानदः मान्य लोकस्वामीत लोकधृक् सुमेधा मेधज धन्य सत्यमेध धराधरः तेजोव्रसः द्युतिधरः सर्वशस्त्रभृतांबरः प्रग्रह निग्रह व्यग्रह नैकशृंगः गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भाव चतुर्वेदवित् एकपात समावर्तः निवृतात्मा दुर्जय दुरतिक्रमा दुर्लभः दुर्गमः दुर्गः दुरावासः दुरारिहा शुभांगः लोकसारंगः सुतंतु तंतुवर्धन इंद्रकर्मा महाकर्मा कृतागमः उद्धव सुंदरः सुंदर रत्नाभः सुलोचनः अर्कः भाजसनः श्रृंगी जयन्तः सर्वविजयी सुवर्णबिंदु अच्छोभ्यः सर्वभागी सुरेश्वरः महाहृदः महागर्तः महाभूत महानिधि कुमुदः कुंदरः कुन्दः पर्जन्य पावनः अनिलः अमृतासः अमृतवपु सर्वज्ञ सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजित शत्रुतापनः निग्रोधः उदुम्बरः अश्वत्थः चारूरान्ध्रनिषूदनः सहस्रार्ची सप्तजिभ्यः सप्तधा सप्तवाहनः अमूर्तिः अनघः अचिन्त्य भयकृत भयनाशनः अणु बृहत् क्रसः स्थूलः गुणभृत निर्गुणः महान् अधृता स्वधृता स्वास्य प्रागवंशः वंशवर्धनः भारभृत कथितः योगी योगी स सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णः वायुवाहनः धनुर्धरः धनुर्वेदः दण्डः दमयितादमः अपराजितः सर्वशः नियन्ता अनियमः अयमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियारः अर्हः प्रियकृत प्रीतिवर्धनः विहाय सगति ज्योतिः सुरुचि हुतभुक् विभु रवि विरोचनः सूर्यः सविता रविलोचनः अनन्तः हुतभुक् भोक्ता सुखदः नैकजः अग्रजः अनिर्विण्डः सदा मर्षि लोकाधिष्ठानम् अद्भुतः सनातनतमः कपिलः कपि अव्ययः स्वस्तिदा स्वस्तिकृत स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रमी ऊर्जित शासनः शब्दातिकः शब्दशः शिशिरः सर्वरीकरः अक्रूरः पेशलः दक्षः दक्षिणः क्षमिणाम्बरः विद्वत्तमः वीतभय पुण्यश्रवणकीर्तनः उत्तारणः दुष्कृतिः पुण्यः दुःस्वप्ननाशनः वीरः रक्षणः सन्तः जीवनः परिवस्थितः अनन्तरूपः अनन्तश्री जितमन्यु भयापः चतुरस्र गभीरात्मा विदिशः व्यादिशः दिशः अनादि भूर्भुवः लक्ष्मी सुवीरः रुचिरांगदः जननः जन्मजन्मादि भीम पराक्रमः आधारनिलयः अधाता पुष्पहासः प्रजागरः ऊर्ध्वगः शतपथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्ववित् एकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरः तारः सविता प्रपितामहः यज्ञ यज्ञपति यज्वा यज्ञांग यज्ञवाहनः यज्ञभृत् यज्ञकृत यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्यम् अन्नम् अन्नादः आत्मयोनि स्वयं जातः वैखानः सामगायनः
देवकी नंदनः स्रष्टा क्षितीशः पापनाशनः शंखव्रत नंदकी चक्री सारंगधन्वा गदाधरः रथांगपाणि अच्छोभ्यः सर्वप्रहरणायुधः वनमाली गदी सारंगी शंखी चक्री च नंदकी श्रीमान नारायणो विष्णुर्वासुदेवो अभिरच्वतः। ओम श्री परमात्मने नमः। इति श्री विष्णु सहस्रनाम संपूर्णम। भगवान विष्णु के सहस्र नाम को प्रतिदिन पढ़ता अथवा सुनता है, उसके घर में भगवान विष्णु के साथ साथ माता लक्ष्मी की कृपा सदैव छाई रहती है। इसलिए इस विष्णु सहस्रनाम का प्रतिदिन पाठ करें, सुने, पढ़ें या फिर लिखें, इसको जो भी करें प्रतिदिन एक बार करें। इससे परिवार में सुलह रहती है, कभी भी आपस में कलह नहीं होती है, सुख समृद्धि छाई रहती है। माता लक्ष्मी सदैव भगवान विष्णु के साथ विराजमान रहती हैं, क्योंकि माता लक्ष्मी भगवान विष्णु को छोड़कर कहीं जाती ही नहीं है। इस वीडियो को ज़्यादा से ज़्यादा लोगों में शेयर करें, माता लक्ष्मी की कृपा प्राप्त करें और अपने घर में माता लक्ष्मी को स्थिर लक्ष्मी बनाएं। आप देखेंगे इसके बाद आपके घर में सदैव धन की कृपा बनी रहेगी।